इतः पूर्वं भवन्तः पाठ्यक्रमे निर्धारितानां भू पठ पच सेव् इत्येतेषां भ्वादीयगणीयानां चतुर्णां धातूनां रूपाणि ज्ञातवन्तः। अस्मिन् पाठे अदादिगणस्य अद् अस् हन् धातूनां, जुहोत्यादिगणस्य हु धातोः, दिवादिगणस्य दिव् धातोः, स्वादिगणस्य सु धातोश्च रूपाणि ज्ञास्यन्ति। अत्र अदादिगणस्य प्रथमः धातुः अद् भक्षणे इति, अर्थात् अद् धातुः भक्षणार्थकः सकर्मकः परस्मैपदी च वर्तते। क्रमशः दशसु लकारेषु अद् धातोः रूपाणि भवन्तः पश्यन्तु। लट् लकारः पूर्वम् उक्तं यतोहि सन्धौ कृते लड् लकारः इति रूपं स्यात्, किन्तु बोधसौकर्याय मया सन्धिम् अकृत्वा लट् लकारः इत्युच्यते। अन्यत्रापि भवद्भिः इदं बोध्यम्। अस्तु, इदानीं रूपाणि पश्यामः। अत्ति अत्तः अदन्ति, अत्सि अत्थः अत्थ, अद्मि अद्वः अद्मः। लिट् लकारः जघास जक्षतुः जक्षुः, जघसिथ जक्षथुः जक्ष, जघास अथवा जघस जक्षिव जक्षिम। अथवा लिट् लकारे अन्यान्यपि रूपाणि भवन्ति। आद आदतुः आदुः, आदिथ आदथुः आद, आद आदिव आदिम इति। लुट् लकारः अत्ता अत्तारौ अत्तारः, अत्तासि अत्तास्थः अत्तास्थ, अत्तास्मि अत्तास्वः अत्तास्मः। लिट् लकारः अत्स्यति अत्स्यतः अत्स्यन्ति, अत्स्यसि अत्स्यथः अत्स्यथ, अत्स्यामि अत्स्यावः अत्स्यामः। लोट् लकारः अत्तु अत्ताम् अदन्तु, अद्धि अत्तम् अत्त, अदानि अदाव अदाम। आशीर्विवक्षायां प्रथमपुरुषे मध्यमपुरुषे च एकवचने अत्तात् इत्यपि रूपं भवति इति बोध्यम्। लङ् लकारः आदत् आत्ताम् आदन्, आदः आत्तम् आत्त, आदम् आद्व आद्म। विधिलिङ् लकारः अद्यात् अद्याताम् अद्युः, अद्याः अद्यातम् अद्यात, अद्याम् अद्याव अद्याम। आशीर्लिङ् लकारः अद्यात् अद्यास्ताम् अद्यासुः, अद्याः अद्यास्तम् अद्यास्त, अद्यासम् अद्यास्व अद्यास्म। लुङ् लकारः अघसत् अघसताम् अघसन्, अघसः अघसतम् अघसत, अघसम् अघसाव अघसाम। लृङ् लकारः आत्स्यत् आत्स्यताम् आत्स्यन्, आत्स्यः आत्स्यतम् आत्स्यत, आत्स्यम् आत्स्याव आत्स्याम। कर्तरीरूपाणि भवन्तः दृष्टवन्तः। कर्मणि भावे वा रूपाणि पश्यन्तु। अत्र सङ्केतमात्रं विधीयते। लटि अद्यते अद्येते अद्यन्ते, अद्यसे अद्येथे अद्यध्वे, अद्ये अद्यावहे अद्यामहे। लिटि रूपद्वयम्। आदे आदाते आदिरे, आदिशे आदाथे आदिध्वे, आदे आदिवहे आदिमहे। अथवा जक्षे जक्षाते जक्षिरे, जक्षिषे जक्षाथे जक्षिध्वे, जक्षे जक्षीवहे जक्षीमहे। लुटि अत्ता अत्तारौ अत्तारः, अत्तासे अत्तासाथे अत्ताध्वे, अत्ताहे अत्तास्वहे अत्तास्महे। लिटि अत्स्यते अत्स्येते अत्स्यन्ते, अत्स्यसे अत्स्येथे अत्स्यध्वे, अत्से अत्स्यावहे अत्स्यामहे। लुटि अद्यताम् अद्येताम् अद्यन्ताम्, अद्यस्व अद्येथाम् अद्यध्वम्, अद्यै अद्यावहै अद्यामहै। लङि आद्यत आद्येताम् आद्यन्त, आद्यथाः आद्येथाम् आद्यध्वम्, आद्ये आद्यावहि आद्यामहि। विधिलिङ् लकारे
अद्येत अद्येयाताम् अद्येरन् अद्येथाः अद्येयाथाम् अद्येध्वम् अद्येय अद्येवहि अद्येमहि। आशीर्लिंगी अत्सिष्ट अत्सीयास्ताम् अत्सीरन् अत्सिष्ठः अत्सीयास्थाम् अत्सीध्वम् अत्सीय अत्सीवहि अत्सीमहि। लुङि अघासि अघत्साताम् अघत्सथ अघत्थः अघत्साथाम् अघध्वम् अघत्सि अघत्स्वहि अघत्स्महि। लृङि आत्स्यत आत्स्येताम् आत्स्यन्त आत्स्यथाः आत्स्येथाम् आत्स्यध्वम् आत्स्ये आत्स्यावहि आत्स्यामहि। इत्थं भवद्भिः अद् धातोः रूपाणि ज्ञातानि। इदानीम् अस् धातोः रूपाणि पश्यामः। अस् भुवि अर्थात् अस् धातुः सत्तार्थवाचकः अदादिगणीयः अकर्मकः परस्मैपदी च वर्तते। अस्य कर्तृवाच्यरूपाणि पश्यन्तु। तत्र लट् लकारः अस्ति स्तः सन्ति असि स्थः स्थ अस्मि स्वः स्मः। लिट् लकारे भू आदेशः भवति। अनेकेषु लकारेषु अस् धातोः स्थाने अस्तेर्भूः इत्यनेन भू इत्यादेशः भवति। अतः भूधातुवत् रूपाणि भवन्ति। तद्यथा बभूव बभूवतुः बभूवुः बभूविथ बभूवथुः बभूव बभूव बभूविव बभूविम। लुट् लकारः भविता भवितारो भवितारः भवितासि भवितास्थः भवितास्थ भवितास्मि भवितास्वः भवितास्मः। लिट् लकारः भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यामि भविष्यावः भविष्यामः। लोट् लकारः अस्तु स्तां सन्तु एधि स्तं स्त असानि असाव असाम। आशीर्विवक्षायां मध्यम पुरुषे प्रथम पुरुषे च एकवचने स्तात् स्तात् इत्यपि रूपं भवति। लङ्लकारः आसीत् आस्ताम् आसन् आसीः आस्तम् आस्त आसम् आस्व आस्म। विधिलिङ्गलकारः स्यात् स्यातां स्युः स्याः स्यातं स्यात स्यां स्याव स्याम। आश्रयलिङ्गलकारः भूयात् भूयास्तां भूयासुः भूयाः भूयास्तं भूयास्त भूयासं भूयास्व भूयास्म। लुङ्लकारः अभूत् अभूताम् अभूवन् अभूः अभूतम् अभूत अभूवम् अभूव अभूम। लृङ्लकारः अभविष्यत् अभविष्यताम् अभविष्यन् अभविष्यः अभविष्यतम् अभविष्यत अभविष्यम् अभविष्याव अभविष्याम। कर्तरि अस् धातोः रूपाणि भवद्भिः ज्ञातानि। कर्मणि भावे च अर्थात् कर्मवाच्ये भाववाच्ये च अस् धातोः रूपाणि भूधातुवत् भवन्ति। भूधातोः रूपाणि पूर्वम् एव प्रतिपादितानि। अतः ततः एव भवद्भिः तानि ज्ञातव्यानि। अत्र कश्चन भेदः नास्ति। अस्तु इदानीं हन् धातोः रूपाणि पश्यन्तु। हन् हिंसागत्योः अर्थात् अयं धातुः अदादिगणीयः सकर्मकः परस्मैपदी च वर्तते। अस्य रूपाणि भवन्तः पश्यन्तु क्रमशः दशसु लकारेषु। लट् लकारः हन्ति हतः घ्नन्ति हंसि हथः हथ हन्मि हन्वः हन्मः। लिट् लकारः जघान जघ्नतुः जघ्नुः जघनिथ जघन्थ जघ्नथुः जघ्न जघान अथवा जघन जघ्निव जघ्निम। लुट् लकारः हन्ता हन्तारौ हन्तारः हन्तासि हन्तास्थः हन्तास्थ हन्तास्मि हन्तास्वः हन्तास्मः। लिट् लकारः हनिष्यति हनिष्यतः हनिष्यन्ति हनिष्यसि हनिष्यथः हनिष्यथ हनिष्यामि हनिष्यावः
हनिष्यामः। लोट्लकारः हन्तु हतां घ्नन्तु जहि हतं हत हनानि हनाव हनाम। लङ्लकारः अहन् अहताम् अघ्नन् अहन् अहतम् अहत अहनम् अहन्व अहन्म। विधिलिङ्लकारः हन्यात् हन्यातां हन्युः हन्याः हन्यातं हन्यात हन्यां हन्याव हन्याम। आशीर्लिङ्लकारः वध्यात् वध्यास्तां वध्यासुः वध्याः वध्यास्तं वध्यास्त वध्यासं वध्यास्व वध्यास्म। लुङ्लकारः अवधीत् अवधिष्टाम् अवधिषुः अवधीः अवधिष्टम् अवधिष्ट अवधिशम् अवधिष्व अवधिष्म। लृङ्लकारः अहनिष्यत् अहनिष्यताम् अहनिष्यन् अहनिष्यः अहनिष्यतम् अहनिष्यत अहनिष्यम् अहनिष्याव अहनिष्याम। इत्थं कर्तरि अर्थात् कर्तृवाच्ये हन् धातोः रूपाणि ज्ञातानि भवद्भिः। इदानीं कर्मणि भावे च अर्थात् कर्मवाच्ये भाववाच्ये च हन् धातोः रूपाणि संक्षेपेण अत्र प्रस्तूयन्ते। लटि हन्यते हन्येते हन्यन्ते हन्यसे हन्येथे हन्यध्वे हन्ये हन्यावहे हन्यामहे। लिटि जघ्ने जघ्नाते जघ्निरे जघ्निषे जघ्नाथे जघ्निध्वे जघ्ने जघ्नीवहे जघ्नीमहे। लुटि हन्ता हन्तारौ हन्तारः हन्तासे हन्तासाथे हन्ताध्वे हन्ताहे हन्तास्वहे हन्तास्महे। अथवा घानिता घानितारौ घानितारः घानितासे घानितासाथे घानिताध्वे घानिताहे घानितास्वहे घानितास्महे। लिटि हनिष्यते हनिष्येते हनिष्यन्ते हनिष्यसे हनिष्येथे हनिष्यद्वे हनिष्ये हनिष्यावहे हनिष्यामहे। अथवा घानिष्यते घानिष्येते घानिष्यन्ते घानिष्यसे घानिष्येथे घानिष्यद्वे घानिष्ये घानिष्यावहे घानिष्यामहे। लोटि हन्यतां हन्येतां हन्यन्तां हन्यस्व हन्येथां हन्यध्वं हन्यै हन्यावहै हन्यामहै। लङि अहन्यत अहन्येताम् अहन्यन्त अहन्यथाः अहन्येथाम् अहन्यध्वम् अहन्ये अहन्यावहि अहन्यामहि। विधिलिङ्गि हन्येत हन्येयातां हन्येरन् हन्येथाः हन्येयाथां हन्येध्वम् हन्येय हन्येवहि हन्येमहि। आशीर्लिङ्गि घानिशिष्ट घानिशीयास्तां घानिशीरन् घानिशीष्ठाः घानिशीयास्थां घानिशीध्वम् घानिशीय घानिशीवहि घानिशीमहि। अथवा बधिशिष्ट बधिशीयास्तां बधिशीरन् बधिशिष्ठाः बधिशीयास्थां बधिशीध्वम् वधिशीय वधिशीवहि वधिशीमहि। लुङि अघानि अघानिशाताम् अघानिशत अघानिष्ठाः अघानिशाथाम् अघानिध्वम् अघानिध्वम् अघानिशि अघानिस्वहि अघानिस्महि। अथवा अघानि अहसाताम् अहसत अहथाः अहसाथाम् अहध्वम् अहसि अहस्वहि अहस्महि। अथवा अवधि अवधिशाताम् अवधिशत अवधिष्ठाः अवधिशाथाम् अवधिध्वम् अवधिध्वम् अवधिषि अवधिस्वहि अवधिष्महि। लृङि अहनिष्यत अहनिष्येताम् अहनिष्यन्त अहनिष्यथाः अहनिष्येथाम् अहनिष्यध्वम् अहनिष्ये अहनिष्यावहि अहनिष्यामहि। अथवा अघानिष्यत अघानिष्येताम् अघानिष्यन्त अघानिष्यथाः अघानिष्येथाम् अघानिष्यध्वम् अघानिष्ये अघानिष्यावहि अघानिष्यामहि। इत्थं कर्मणि भावे च रूपाणि भवन्ति।
भवद्भिः नियमं ज्ञात्वा एतेषां प्रयोगो विधातव्यः। इदानीं हू धातोः रूपाणि पश्यामः। हू दानादानयोः अर्थात् हू धातुः जुहुत्यादिगणस्य प्रथमः धातुः वर्तते। अयं सकर्मकः अनीट् परस्मैपदी च वर्तते। अस्य रूपाणि भवन्तः क्रमशः 10 लकारेषु पश्यन्तु। लट् लकारः जुहोति जुहुतः जुह्वति, जुहोषि जुहुथः जुहुथ, जुहोमि जुहुवः जुहुमः। लिट् लकारः जुहवां बभूव जुहवां बभूवतुः जुहवां बभूवुः, जुहवां बभूविथ जुहवां बभूवथुः जुहवां बभूव, जुहवां बभूव जुहवां बभूविव जुहवां बभूविम। अथवा जुहवामास जुहवामासतुः जुहवामासुः, जुहवामासिथ जुहवामासथुः जुहवामास, जुहवामास जुहवामासिव जुहवामासीम। जुह्वाञ्चकार जुह्वाञ्चक्रतुः जुह्वाञ्चक्रुः, जुह्वाञ्चकर्थ जुह्वाञ्चक्रथुः जुह्वाञ्चक्र, जुह्वाञ्चकार अथवा जुह्वाञ्चकर जुह्वाञ्चक्रिव जुह्वाञ्चक्रिम। अथवा यदि आम् प्रत्ययः न भवति तदा जुहाव जुह्वतुः जुहुवुः, जुहविथ अथवा जुहोथ जुहुवथुः जुहुव, जुहाव अथवा जुहव जुहुविव जुहुविम। लुट् लकारः होता होतारौ होतारः, होतासि होतास्थः होतास्थ, होतास्मि होतास्वः होतास्मः। लिट् लकारः होष्यति होष्यतः होष्यन्ति, होष्यसि होष्यथः होष्यथ, होष्यामि होष्यावः होष्यामः। लोट् लकारः जुहोतु जुहुतां जुह्वतु, जुहुधि जुहुतं जुहुत, जुहवानि जुहवाव जुहवाम। आश्रयविवक्षायां जुहुतात् जुहुतात् इत्यपि रूपं बोध्यम्। लङ् लकारः अजुहोत् अजुहुताम् अजुहवुः, अजुहोः अजुहुतम् अजुहुत, अजुहवम् अजुहुव अजुहुम। विधिलिङ् लकारः जुहुयात् जुहुयातां जुहुयुः, जुहुयाः जुहुयातं जुहुयात, जुहुयां जुहुयाव जुहुयाम। आश्रयलिङ् लकारः हूयात् हूयास्तां हूयासुः, हूयः हूयास्तं हूयास्थ, हूयासं हूयास्व हूयास्म। लुङ् लकारः अहौसीत् अहौष्टाम् अहौषुः, अहौषीः अहौष्टम् अहौष्ट, अहौषम् अहौष्व अहौष्म। लृङ् लकारः अहोष्यत् अहोष्यताम् अहोष्यन्, अहोष्यः अहोष्यतम् अहोष्यत, अहोष्यम् अहोष्याव अहोष्याम। हू धातोः कर्तरि भवन्तः रूपाणि दृष्टवन्तः। इदानीं कर्मणि भावे च रूपाणि पश्यन्तु। लटि हूयते हूयेते हूयन्ते, हूयसे हूयेथे हूयध्वे, हूये हूयावहे हूयामहे। लिटि चतुर्विधानि रूपाणि भवन्ति। जुह्वाञ्चक्रे जुह्वाञ्चक्राते जुह्वाञ्चक्रिरे, जुह्वाञ्चक्रिषे जुह्वाञ्चक्राथे जुह्वाञ्चक्रिध्वे, जुह्वाञ्चक्रे जुह्वाञ्चक्रिवहे जुह्वाञ्चक्रिमहे। अथवा जुह्वां बभूवे जुह्वां बभूवाते जुह्वां बभूविरे, जुह्वां बभूविषे जुह्वां बभूवाथे जुह्वां बभूविध्वे, जुह्वां बभूवे जुह्वां बभूविवहे जुह्वां बभूविमहे। अथवा जुह्वामासे जुह्वामासाते जुह्वामासिरे, जुह्वामासिषे जुह्वामासाथे जुह्वामासिध्वे, जुह्वामासे जुह्वामासिवहे जुह्वामासीमहे। अथवा जुह्वे जुह्वाते जुह्विरे, जुह्विषे जुह्वाथे जुह्विध्वे जुह्विध्वे, जुह्वे जुह्वीवहे जुह्वीमहे। एवमेव लुटि होता होतारौ होतारः, होतासे होतासाथे होताध्वे, होताहे होतास्वहे होतास्महे। अथवा
हाविता हावितारो हावितारः हावितासे हावितासाथे हाविताद्वे हाविताहे हावितास्वहे हावितास्महे। लिटि होष्यते होष्येते होष्यन्ते होष्यसे होष्येथे होष्यद्वे होष्ये होष्यावहे होष्यामहे। अथवा हाविष्यते हाविष्येते हाविष्यन्ते हाविष्यसे हाविष्येथे हाविष्यद्वे हाविष्ये हाविष्यावहे हाविष्यामहे। लोटि हूयताम हूयेताम हूयन्ताम हूयस्व हूयेथाम हूयध्वम हूयै हूयावहै हूयामहे। लङि अहूयत अहूयेताम अहूयन्त अहूयत अहूयेताम अहूयन्त अहूयथाः अहूयेथाम अहूयध्वम अहूये अहूयावहि अहूयामहे। विधिलिङि हूयेत हूयेयाताम हूयेरन् हूयेथाः हूयेयाथाम हूयेध्वम हूये हूयेवहि हूयेमहि। आशीर्लिङि होशिष्ट होशीयास्ताम होशीरन् होशिष्ठाः होशीयास्थाम होशीध्वम होशीय होशीवहि होशीमहि। अथवा हाविशिष्ट हाविशीयास्ताम हाविशीरन् हाविशिष्ठाः हाविशीयास्थाम हाविशीध्वम हाविशीय हाविशीवहि हाविशीमहि। लुङि अहावि अहाविशाताम अहाविशत अहाविष्ठाः अहाविशाथाम अहाविध्वम अहाविषि अहाविश्वहि अहाविस्महि। लृङि अहोष्यत अहोष्येताम अहोष्यन्त अहोष्यथाः अहोष्येथाम अहोष्यध्वम अहोष्ये अहोष्यावहि अहोष्यामहि। अथवा अहाविष्यत अहाविष्येताम अहाविष्यन्त अहाविष्यथाः अहाविष्येथाम अहाविष्यध्वम अहाविष्ये अहाविष्यावहि अहाविष्यामहि। इत्थं कर्मणि भावे च रूपाणि भवन्ति। इदानीं दिवुधातोः रूपाणि पश्यामः। दिवुधातोः अनेके अर्थाः सन्ति। तद्यथा क्रीडा विजिगीषा व्यवहार द्युति स्तुति मोद मद स्वप्न कान्ति गतिषु अयं धातुः वर्तते। दिवादिगणस्य प्रथमः अयं धातुः वर्तते। सेट् परस्मैपदी च वर्तते। अर्थानुसारेण अयम् अकर्मकः सकर्मको वा भवति। अस्य रूपाणि पश्यामः। दशसु अपि लकारेषु क्रमशः लट्लकारः दिव्यति दिव्यतः दिव्यन्ति दिव्यसि दिव्यथः दिव्यथ दिव्यामि दिव्यावः दिव्यामः। लिट्लकारः दिदेव दिदिवतुः दिदिवुः दिदेविथ दिदिविथु दिदिवथुः दिदिव दिदेव दिदिविव दिदिविम। लुट्लकारः देविता देवितारौ देवितारः देवितासि देवितास्थः देवितास्थ देवितास्मि देवितास्वः देवितास्मः। लिट्लकारः देविष्यति देविष्यतः देविष्यन्ति देविष्यसि देविष्यथः देविष्यथ देविष्यामि देविष्यावः देविष्यामः। लोट्लकारः दिव्यतु दिव्यतां दिव्यन्तु दिव्य दिव्यतं दिव्यत दिव्यानि दिव्याव दिव्याम। आशीर्विवक्षायां प्रथमपुरुषे मध्यमपुरुषे च एकवचने दिव्यतात् इत्यपि रूपं भवति। लङ्लकारः अदिव्यत् अदिव्यताम् अदिव्यन् अदिव्यः अदिव्यतम् अदिव्यत अदिव्यम् अदिव्याव अदिव्याम। विधिलिङ्लकारः दिव्येत् दिव्येतां दिव्येयुः दिव्येः दिव्येतं दिव्येत दिव्येयं दिव्येव दिव्येम। आश्रलिङ्लकारः दिव्यात् दिव्यास्तां दिव्यासुः दिव्याः दिव्यास्तं दिव्यास्त दिव्यासं दिव्यास्व दिव्यास्म। लुङ्लकारः अदेवीत् अदेविष्टाम् अदेविषुः अदेवीः अदेविष्टम् अदेविष्ट अदेविषम् अदेविष्व अदेविष्म। लृङ्लकारः अदेविष्यत् अदेविष्यताम् अदेविष्यन् अदेविष्यः अदेविष्यतम् अदेविष्यत अदेविष्यम् अदेविष्याव अदेविष्याम। इत्थं भवद्भिः कर्तृवाच्यरूपाणि दृष्टानि। इदानीं
कर्मणि भावे च रूपाणि पश्यन्तु। लटि दिव्यते दिव्येते दिव्यन्ते दिव्यसे दिव्येथे दिव्यध्वे दिव्ये दिव्यावहे दिव्यामहे। लिटि दिदिवे दिदिवाते दिदिवीरे दिदिविषे दिदिवाथे दिदिविड्वे दिदिविद्वे दिदिवे दिदिवीवहे दिदिवीमहे। लुटि देविता देवितारो देवितारः देवितासे देवितासाथे देविताध्वे देविताहे देवितास्वहे देवितास्महे। लृटि देविष्यते देविष्येते देविष्यन्ते देविष्यसे देविष्येथे देविष्यध्वे देविष्ये देविष्यावहे देविष्यामहे। लोटि दिव्यतां दिव्येतां दिव्यन्तां दिव्यस्व दिव्येथां दिव्यध्वं दिव्यै दिव्यावहै दिव्यामहै। लङि अदिव्यत अदिव्येतां अदिव्यन्त अदिव्यथाः अदिव्येथां अदिव्यध्वं अदिव्ये अदिव्यावहि अदिव्यामहि। विधिलिङि दिव्येत दिव्येयातां दिव्येरन् दिव्येथाः दिव्येयाथां दिव्येध्वं दिव्येय दिव्येवहि दिव्येमहि। आश्रलिङि देविशिष्ट देविशीयास्तां देविशीरन् देविशिष्ठाः देविशीयास्तां देविशीध्वं देविशीय देविशीवहि देविशीमहि। लुङि अदेवि अदेविशाताम् अदेविशत अदेविष्ठाः अदेविशाथाम् अदेविध्वम् अदेविध्वम् अदेविषि अदेविस्वहि अदेविस्महि। लृङि अदेविष्यत अदेविष्येताम् अदेविष्यन्त अदेविष्यथाः अदेविष्येथाम् अदेविष्यध्वम् अदेविष्ये अदेविष्यावहि अदेविष्यामहि। इत्थं द्विधातुः रूपाणि भवन्ति। सुई अभिसवे अर्थात सु धातुः स्नान निष्पीडनाद्यर्थवाची स्नानार्थे अकर्मकः अन्यत्र सकर्मकः अनीट् उभयपदी स्वादिगणस्य प्रथमः एष धातुः वर्तते। अस्य रूपाणि पश्यन्तु। लट्लकारः सुनोति सुनुतः सुन्वन्ति सुनोषि सुनुथः सुनुथ सुनोमि सुनुवः अथवा सुन्वः सुनुमः अथवा सुन्मः। लिट्लकारः सुषाव सुषुवतुः सुषुवुः सुषविथ अथवा सुषोथ सुषुवथुः सुषुव सुषाव अथवा सुषव सुषुविव सुषुविम। लुट्लकारः सोता सोतारो सोतारः सोतासि सोतास्थः सोतास्थ सोतास्मि सोतास्वः सोतास्मः। लिट्लकारः सोष्यति सोष्यतः सोष्यन्ति सोष्यसि सोष्यथः सोष्यथ सोष्यामि सोष्यावः सोष्यामः। लोट्लकारः सुनोतु सुनुतां सुन्वन्तु सुनु सुनुतं सुनुत सुनवानि सुनवाव सुनवाम। आशीर्विवक्षायां प्रथमपुरुषे मध्यमपुरुषे च एकवचने सुनुतात् सुनुतात् इदमपि बोध्यम्। लङ्लकारः असुनोत् असुनुताम् असुन्वन् असुनोः असुनुतम् असुनुत असुनवम् असुनुव अथवा असुन्व असुनुम अथवा असुन्म। विधिलिङ्लकारः सुनुयात् सुनुयातां सुनुयुः सुनुयाः सुनुयातं सुनुयात सुनुयां सुनुयाव सुनुयाम। आशीर्लिङ्लकारः सूयात् सूयास्तां सूयासुः सूयाः सूयास्तं सूयास्त सूयासं सूयास्व सूयास्म। लुङ्लकारः असावीत् असाविष्टाम् असाविषुः असावीः असाविष्टम् असाविष्ट असाविषम् असाविश्व असाविस्म। लृङ्लकारः असोष्यत् असोष्यताम् असोष्यन् असोष्यः असोष्यतम् असोष्यत असोष्यम् असोष्याव असोष्याम। प्रश्मयपदरूपाणि भवद्भिः दृष्टानि। अस्य धातोः आत्मनेपदरूपाण्यपि भवन्तः क्रमशः सर्वेष्वपि लकारेषु पश्यन्तु। तत्र लट्लकारः सुनुते सुन्वाते सुन्वते सुनुषे सुन्वाथे सुनुध्वे सुन्वे सुनुवहे अथवा सुन्वहे सुनुमहे अथवा सुन्महे। लिट्लकारः सुषुवे सुषुवाते सुषुविरे सुषुविषे सुषुवाथे सुषुविड्वे अथवा सुषुविद्वे सुषुवे सुषुवीवहे सुषुवीमहे। लुट्लकारः सोता सोतारो सोतारः सोतासे सोतासाथे सोताध्वे
सोताहे सोतास्वहे सोतास्महे। लिट् लकारः सोष्यते सोष्येते सोष्यन्ते सोष्यसे सोष्येथे सोष्यध्वे सोष्ये सोष्यावहे सोष्यामहे। लोट् लकारः सुनुतां सुन्वातां सुन्वतां सुनुष्व सुन्वाथां सुनुध्वं सुनवै सुनवावहै सुनवामहै। लङ् लकारः असुनुत असुन्वाताम् असुन्वत असुनुथाः असुन्वाथाम् असुनुध्वम् असुन्वी असुन्वहि अथवा असुन्वहि असुनुमहि अथवा असुन्महि। विधिलिङ् लकारः सुन्वीत सुन्वीयातां सुन्वीरन् सुन्वीथाः सुन्वीयाथां सुन्वीध्वं सुन्वीय सुन्वीवहि सुन्वीमहि। आशीर्लिङ् लकारः सोशिष्ट सोषीयास्तां सोषीरन् सोशिष्ठाः सोषीयास्तां सोषीध्वं सोषीय सोषीवहि सोषीमहि। लुङ् लकारः असोष्ट असोषाताम् असोषत असोष्ठाः असोषाथाम् असोढ्वम् असोषि असोस्वहि असोस्महि। लृङ् लकारः असोष्यत असोष्येताम् असोष्यन्त असोष्यथाः असोष्येथाम् असोष्यध्वम् असोष्ये असोष्यावहि असोष्यामहि। इत्थं कर्तृवाच्ये अर्थात् कर्तरि अस्य धातोः रूपाणि भवद्भिः दृष्टानि। कर्मणि भावे च अत्र संकेतरूपेण प्रस्तूयन्ते। पश्यन्तु भवन्तः। लटि सूयते सूयेते सूयन्ते सूयसे सूयेथे सूयध्वे सूये सूयावहे सूयामहे। लिटि सुसुवे सुसुवाते सुसुवीरे सुसुविषे सुसुवाथे सुसुविध्वे सुसुवे सुसुवीवहे सुसुवीमहे। लुटि सोता सोतारो सोतारः सोतासे सोतासाथे सोताध्वे सोताहे सोतास्वहे सोतास्महे। अथवा साविता सावितारो सावितारः सावितासे सावितासाथे साविताध्वे साविताहे सावितास्वहे सावितास्महे। लिटि सोष्यते सोष्येते सोष्यन्ते सोष्यसे सोष्येथे सोष्यध्वे सोष्ये सोष्यावहे सोष्यामहे। अथवा साविष्यते साविष्येते साविष्यन्ते साविष्यसे साविष्येथे साविष्यध्वे साविष्ये साविष्यावहे साविष्यामहे। लोटि सूयतां सूयेतां सूयन्तां सूयस्व सूयेथां सूयध्वं सूयै सूयावहै सूयामहै। लङि असूयत असूयेताम् असूयन्त असूयथाः असूयेथाम् असूयध्वम् असूये असूयावहि असूयामहि। विधिलिङ्गि सूयेत सूयेयातां सूयेरन् सूयेथाः सूयेयाथां सूयेध्वं सूयेय सूयेवहि सूयेमहि। आशीर्लिङ्गि सोशिष्ट सोषीयास्तां सोषीरन् सोशिष्ठाः सोषीयास्तां सोषीध्वं सोषीय सोषीवहि सोषीमहि। अथवा साविशिष्ट साविषीयास्तां साविशीरन् साविशिष्ठाः साविशीयास्थां साविशीध्वं साविशीय साविशीवहि साविशीमहि। लुङि असावि असाविषाताम् असाविशत असाविष्ठाः असाविषाथाम् असाविध्वम् असाविषि असाविश्वहि असाविष्महि। अथवा असावि अशोषाताम् अशोषत अशोष्ठाः अशोषाथाम् अशोढ्वम् अशोषि अशोस्वहि अशोस्महि। लृङि अशोष्यत अशोष्येताम् अशोष्यन्त अशोष्यथाः अशोष्येथाम् अशोष्यध्वम् अशोष्ये अशोष्यावहि अशोष्यामहि। अथवा असाविष्यत असाविष्येताम् असाविष्यन्त असाविष्यथाः असाविष्येथाम् असाविष्यध्वम् असाविष्ये असाविष्यावहि असाविष्यामहि। इत्थं कर्मणि भावे च रूपाणि भवन्ति भवद्भिः दृष्टानि। अस्मिन् पाठे भवन्तः अदादिगणस्य अद् अस् हन् इत्येतेषां त्रयाणां धातूनां जुहोत्यादिगणस्य हु धातोः दिवादिगणस्य दिव् धातोः स्वादिगणस्य सुधातोश्च रूपाणि ज्ञातवन्तः। तत्र सुधातुः उभयपदी वर्तते। अन्ये धातवः परस्मैपदिनः सन्ति इत्यादिकं सर्वमपि ज्ञातवन्तः।
तेषाम् अर्थः अपि ज्ञाता भवद्भिः, अतः पुनः पुनः तदभ्यासः करणीयः। अवशिष्टानां धातूनां रूपाणि अग्रिमे पाठे भवद्भिः ज्ञास्यन्ते। तावदा